तृप्तां तर्पयन्ति पद्मे स्थितां पद्मवर्णां तामिव भवये श्रियं तां सुस्मितां हिरण्याप्रकारामारद्रां ज्वलन्ति तृप्तां तर्पयन्ति पद्मे स्थितां पद्मवर्णां तामिव भवये श्रियं तां सुस्मितां हिरण्याप्रकारामारद्रां ज्वलन्ति तृप्तां तर्पयन्ति पद्मे स्थितां पद्मवर्णां तामिव भवये श्रियं तां सुस्मितां हिरण्याप्रकारामारद्रां ज्वलन्ति तृप्तां तर्पयन्ति पद्मे स्थितां पद्मवर्णां तामिव भवये श्रियं तां सुस्मितां हिरण्याप्रकारामारद्रां ज्वलन्ति तृप्तां तर्पयन्ति पद्मे स्थितां पद्मवर्णां तामिव भवये श्रियं तां सुस्मितां हिरण्याप्रकारामारद्रां ज्वलन्ति तृप्तां तर्पयन्ति पद्मे स्थितां पद्मवर्णां तामिव भवये श्रियं तां सुस्मितां हिरण्याप्रकारामारद्रां ज्वलन्ति तृप्तां तर्पयन्ति पद्मे स्थितां पद्मवर्णां तामिव भवये श्रियं तां सुस्मितां हिरण्याप्रकारामारद्रां ज्वलन्ति तृप्तां तर्पयन्ति पद्मे स्थितां पद्मवर्णां तामिव भवये श्रियं तां सुस्मितां हिरण्याप्रकारामारद्रां ज्वलन्ति तृप्तां तर्पयन्ति पद्मे स्थितां पद्मवर्णां तामिव भवये श्रियं तां सुस्मितां हिरण्याप्रकारामारद्रां ज्वलन्ति तृप्तां तर्पयन्ति पद्मे स्थितां पद्मवर्णां तामिव भवये श्रियं तां सुस्मितां हिरण्याप्रकारामारद्रां ज्वलन्ति तृप्तां तर्पयन्ति पद्मे स्थितां पद्मवर्णां तामिव भवये श्रियं तां सुस्मितां
हिरण्याभ्रकारामारद्रा ज्वलन्ती तृप्तां तर्पयन्ती पद्मे स्थितां पद्मवर्णां तामियो भवये श्रियं तां सोऽस्मितां हिरण्याभ्रकारामारद्रा ज्वलन्ती तृप्तां तर्पयन्ती पद्मे स्थितां पद्मवर्णां तामियो भवये श्रियं तां सोऽस्मितां हिरण्याभ्रकारामारद्रा ज्वलन्ती तृप्तां तर्पयन्ती पद्मे स्थितां पद्मवर्णां तामियो भवये श्रियं तां सोऽस्मितां हिरण्याभ्रकारामारद्रा ज्वलन्ती तृप्तां तर्पयन्ती पद्मे स्थितां पद्मवर्णां तामियो भवये श्रियं तां सोऽस्मितां हिरण्याभ्रकारामारद्रा ज्वलन्ती तृप्तां तर्पयन्ती पद्मे स्थितां पद्मवर्णां तामियो भवये श्रियं तां सोऽस्मितां हिरण्याभ्रकारामारद्रा ज्वलन्ती तृप्तां तर्पयन्ती पद्मे स्थितां पद्मवर्णां तामियो भवये श्रियं तां सोऽस्मितां हिरण्याभ्रकारामारद्रा ज्वलन्ती तृप्तां तर्पयन्ती पद्मे स्थितां पद्मवर्णां तामियो भवये श्रियं तां सोऽस्मितां हिरण्याभ्रकारामारद्रा ज्वलन्ती तृप्तां तर्पयन्ती पद्मे स्थितां पद्मवर्णां तामियो भवये श्रियं तां सोऽस्मितां हिरण्याभ्रकारामारद्रा ज्वलन्ती तृप्तां तर्पयन्ती पद्मे स्थितां पद्मवर्णां तामियो भवये श्रियं तां सोऽस्मितां हिरण्याभ्रकारामारद्रा ज्वलन्ती तृप्तां तर्पयन्ती पद्मे स्थितां पद्मवर्णां तामियो भवये श्रियं तां सोऽस्मितां हिरण्याभ्रकारामारद्रा ज्वलन्ती तृप्तां तर्पयन्ती पद्मे स्थितां पद्मवर्णां
तृप्तां तर्पयन्ति पद्मे स्थितां पद्मवर्णां तामियो भवये श्रियं सोऽस्मितां हिरण्याप्रकारामारद्रां ज्वलन्ति तृप्तां तर्पयन्ति पद्मे स्थितां पद्मवर्णां तामियो भवये श्रियं सोऽस्मितां हिरण्याप्रकारामारद्रां ज्वलन्ति तृप्तां तर्पयन्ति पद्मे स्थितां पद्मवर्णां तामियो भवये श्रियं सोऽस्मितां हिरण्याप्रकारामारद्रां ज्वलन्ति तृप्तां तर्पयन्ति पद्मे स्थितां पद्मवर्णां तामियो भवये श्रियं सोऽस्मितां हिरण्याप्रकारामारद्रां ज्वलन्ति तृप्तां तर्पयन्ति पद्मे स्थितां पद्मवर्णां तामियो भवये श्रियं सोऽस्मितां हिरण्याप्रकारामारद्रां ज्वलन्ति तृप्तां तर्पयन्ति पद्मे स्थितां पद्मवर्णां तामियो भवये श्रियं सोऽस्मितां हिरण्याप्रकारामारद्रां ज्वलन्ति तृप्तां तर्पयन्ति पद्मे स्थितां पद्मवर्णां तामियो भवये श्रियं सोऽस्मितां हिरण्याप्रकारामारद्रां ज्वलन्ति तृप्तां तर्पयन्ति पद्मे स्थितां पद्मवर्णां तामियो भवये श्रियं सोऽस्मितां हिरण्याप्रकारामारद्रां ज्वलन्ति तृप्तां तर्पयन्ति पद्मे स्थितां पद्मवर्णां तामियो भवये श्रियं सोऽस्मितां हिरण्याप्रकारामारद्रां ज्वलन्ति तृप्तां तर्पयन्ति पद्मे स्थितां पद्मवर्णां तामियो भवये श्रियं सोऽस्मितां हिरण्याप्रकारामारद्रां ज्वलन्ति तृप्तां तर्पयन्ति पद्मे स्थितां पद्मवर्णां तामियो भवये श्रियं सोऽस्मितां
तृप्तां तर्पयन्ति पद्मे स्थितां पद्मवर्णां तामियो भवये श्रियं तां सोऽस्मितां हिरण्याप्रकारामारद्रां ज्वलन्ति तृप्तां तर्पयन्ति पद्मे स्थितां पद्मवर्णां तामियो भवये श्रियं तां सोऽस्मितां हिरण्याप्रकारामारद्रां ज्वलन्ति तृप्तां तर्पयन्ति पद्मे स्थितां पद्मवर्णां तामियो भवये श्रियं तां सोऽस्मितां हिरण्याप्रकारामारद्रां ज्वलन्ति तृप्तां तर्पयन्ति पद्मे स्थितां पद्मवर्णां तामियो भवये श्रियं तां सोऽस्मितां हिरण्याप्रकारामारद्रां ज्वलन्ति तृप्तां तर्पयन्ति पद्मे स्थितां पद्मवर्णां तामियो भवये श्रियं तां सोऽस्मितां हिरण्याप्रकारामारद्रां ज्वलन्ति तृप्तां तर्पयन्ति पद्मे स्थितां पद्मवर्णां तामियो भवये श्रियं तां सोऽस्मितां हिरण्याप्रकारामारद्रां ज्वलन्ति तृप्तां तर्पयन्ति पद्मे स्थितां पद्मवर्णां तामियो भवये श्रियं तां सोऽस्मितां हिरण्याप्रकारामारद्रां ज्वलन्ति तृप्तां तर्पयन्ति पद्मे स्थितां पद्मवर्णां तामियो भवये श्रियं तां सोऽस्मितां हिरण्याप्रकारामारद्रां ज्वलन्ति तृप्तां तर्पयन्ति पद्मे स्थितां पद्मवर्णां तामियो भवये श्रियं तां सोऽस्मितां हिरण्याप्रकारामारद्रां ज्वलन्ति तृप्तां तर्पयन्ति पद्मे स्थितां पद्मवर्णां तामियो भवये श्रियं तां सोऽस्मितां हिरण्याप्रकारामारद्रां ज्वलन्ति तृप्तां तर्पयन्ति पद्मे स्थितां पद्मवर्णां तामियो भवये श्रियं तां सोऽस्मि
पद्मे स्थिता पद्मवर्णा तामियो भवये श्रियं ता सुस्मिता हिरण्याप्रकारा मारद्रा ज्वलन्ती तृप्ता तर्पयन्ती पद्मे स्थिता पद्मवर्णा तामियो भवये श्रियं ता सुस्मिता हिरण्याप्रकारा मारद्रा ज्वलन्ती तृप्ता तर्पयन्ती पद्मे स्थिता पद्मवर्णा तामियो भवये श्रियं ता सुस्मिता हिरण्याप्रकारा मारद्रा ज्वलन्ती तृप्ता तर्पयन्ती पद्मे स्थिता पद्मवर्णा तामियो भवये श्रियं ता सुस्मिता हिरण्याप्रकारा मारद्रा ज्वलन्ती तृप्ता तर्पयन्ती पद्मे स्थिता पद्मवर्णा तामियो भवये श्रियं ता सुस्मिता हिरण्याप्रकारा मारद्रा ज्वलन्ती तृप्ता तर्पयन्ती पद्मे स्थिता पद्मवर्णा तामियो भवये श्रियं ता सुस्मिता हिरण्याप्रकारा मारद्रा ज्वलन्ती तृप्ता तर्पयन्ती पद्मे स्थिता पद्मवर्णा तामियो भवये श्रियं ता सुस्मिता हिरण्याप्रकारा मारद्रा ज्वलन्ती तृप्ता तर्पयन्ती पद्मे स्थिता पद्मवर्णा तामियो भवये श्रियं ता सुस्मिता हिरण्याप्रकारा मारद्रा ज्वलन्ती तृप्ता तर्पयन्ती पद्मे स्थिता पद्मवर्णा तामियो भवये श्रियं ता सुस्मिता हिरण्याप्रकारा मारद्रा ज्वलन्ती तृप्ता तर्पयन्ती पद्मे स्थिता पद्मवर्णा तामियो भवये श्रियं ता सुस्मिता हिरण्याप्रकारा मारद्रा ज्वलन्ती तृप्ता तर्पयन्ती पद्मे स्थिता पद्मवर्णा तामियो भवये श्रियं ता सुस्मिता हिरण्याप्रकारा
प्रकारामारद्रा ज्वलन्ती तृप्तां तर्पयन्ती पद्मे स्थिता पद्मवर्णा तामिवो भवये श्रियं सोऽस्मिता हिरण्यप्रकारामारद्रा ज्वलन्ती तृप्तां तर्पयन्ती पद्मे स्थिता पद्मवर्णा तामिवो भवये श्रियं सोऽस्मिता हिरण्यप्रकारामारद्रा ज्वलन्ती तृप्तां तर्पयन्ती पद्मे स्थिता पद्मवर्णा तामिवो भवये श्रियं सोऽस्मिता हिरण्यप्रकारामारद्रा ज्वलन्ती तृप्तां तर्पयन्ती पद्मे स्थिता पद्मवर्णा तामिवो भवये श्रियं सोऽस्मिता हिरण्यप्रकारामारद्रा ज्वलन्ती तृप्तां तर्पयन्ती पद्मे स्थिता पद्मवर्णा तामिवो भवये श्रियं सोऽस्मिता हिरण्यप्रकारामारद्रा ज्वलन्ती तृप्तां तर्पयन्ती पद्मे स्थिता पद्मवर्णा तामिवो भवये श्रियं सोऽस्मिता हिरण्यप्रकारामारद्रा ज्वलन्ती तृप्तां तर्पयन्ती पद्मे स्थिता पद्मवर्णा तामिवो भवये श्रियं सोऽस्मिता हिरण्यप्रकारामारद्रा ज्वलन्ती तृप्तां तर्पयन्ती पद्मे स्थिता पद्मवर्णा तामिवो भवये श्रियं सोऽस्मिता हिरण्यप्रकारामारद्रा ज्वलन्ती तृप्तां तर्पयन्ती पद्मे स्थिता पद्मवर्णा तामिवो भवये श्रियं सोऽस्मिता हिरण्यप्रकारामारद्रा ज्वलन्ती तृप्तां तर्पयन्ती पद्मे स्थिता पद्मवर्णा तामिवो भवये श्रियं सोऽस्मिता हिरण्यप्रकारामारद्रा ज्वलन्ती तृप्तां तर्पयन्ती पद्मे स्थिता पद्मवर्णा तामिवो
तृप्तां तर्पयन्ति पद्मे स्थितां पद्मवर्णां तामियो भवये श्रियं तां सोऽस्मितां हिरण्याभ्रकारामार्द्रां ज्वलन्ती तृप्तां तर्पयन्ति पद्मे स्थितां पद्मवर्णां तामियो भवये श्रियं तां सोऽस्मितां हिरण्याभ्रकारामार्द्रां ज्वलन्ती तृप्तां तर्पयन्ति पद्मे स्थितां पद्मवर्णां तामियो भवये श्रियं तां सोऽस्मितां हिरण्याभ्रकारामार्द्रां ज्वलन्ती तृप्तां तर्पयन्ति पद्मे स्थितां पद्मवर्णां तामियो भवये श्रियं तां सोऽस्मितां हिरण्याभ्रकारामार्द्रां ज्वलन्ती तृप्तां तर्पयन्ति पद्मे स्थितां पद्मवर्णां तामियो भवये श्रियं तां सोऽस्मितां हिरण्याभ्रकारामार्द्रां ज्वलन्ती तृप्तां तर्पयन्ति पद्मे स्थितां पद्मवर्णां तामियो भवये श्रियं तां सोऽस्मितां हिरण्याभ्रकारामार्द्रां ज्वलन्ती तृप्तां तर्पयन्ति पद्मे स्थितां पद्मवर्णां तामियो भवये श्रियं तां सोऽस्मितां हिरण्याभ्रकारामार्द्रां ज्वलन्ती तृप्तां तर्पयन्ति पद्मे स्थितां पद्मवर्णां तामियो भवये श्रियं तां सोऽस्मितां हिरण्याभ्रकारामार्द्रां ज्वलन्ती तृप्तां तर्पयन्ति पद्मे स्थितां पद्मवर्णां तामियो भवये श्रियं तां सोऽस्मितां हिरण्याभ्रकारामार्द्रां ज्वलन्ती तृप्तां तर्पयन्ति पद्मे स्थितां पद्मवर्णां तामियो भवये श्रियं तां सोऽस्मितां हिरण्याभ्रकारामार्द्रां ज्वलन्ती तृप्तां तर्पयन्ति पद्मे स्थितां पद्मवर्णां तामियो भवये श्रियं तां सोऽस्मितां
तृप्तां तर्पयन्ति पद्मे स्थितां पद्मवर्णां तामियो भवये श्रियं तां सोऽस्मितां हिरण्याप्रकारामारद्रां ज्वलन्ति तृप्तां तर्पयन्ति पद्मे स्थितां पद्मवर्णां तामियो भवये श्रियं तां सोऽस्मितां हिरण्याप्रकारामारद्रां ज्वलन्ति तृप्तां तर्पयन्ति पद्मे स्थितां पद्मवर्णां तामियो भवये श्रियं तां सोऽस्मितां हिरण्याप्रकारामारद्रां ज्वलन्ति तृप्तां तर्पयन्ति पद्मे स्थितां पद्मवर्णां तामियो भवये श्रियं तां सोऽस्मितां हिरण्याप्रकारामारद्रां ज्वलन्ति तृप्तां तर्पयन्ति पद्मे स्थितां पद्मवर्णां तामियो भवये श्रियं तां सोऽस्मितां हिरण्याप्रकारामारद्रां ज्वलन्ति तृप्तां तर्पयन्ति पद्मे स्थितां पद्मवर्णां तामियो भवये श्रियं तां सोऽस्मितां हिरण्याप्रकारामारद्रां ज्वलन्ति तृप्तां तर्पयन्ति पद्मे स्थितां पद्मवर्णां तामियो भवये श्रियं तां सोऽस्मितां हिरण्याप्रकारामारद्रां ज्वलन्ति तृप्तां तर्पयन्ति पद्मे स्थितां पद्मवर्णां तामियो भवये श्रियं तां सोऽस्मितां हिरण्याप्रकारामारद्रां ज्वलन्ति तृप्तां तर्पयन्ति पद्मे स्थितां पद्मवर्णां तामियो भवये श्रियं तां सोऽस्मितां हिरण्याप्रकारामारद्रां ज्वलन्ति तृप्तां तर्पयन्ति पद्मे स्थितां पद्मवर्णां तामियो भवये श्रियं तां सोऽस्मितां हिरण्याप्रकारामारद्रां ज्वलन्ति तृप्तां तर्पयन्ति पद्मे स्थितां पद्मवर्णां तामियो भवये श्रियं तां सोऽस्मितां
हिरण्यप्रकारामार्द्रा ज्वलन्ती तृप्तां तर्पयन्ती पद्मे स्थिता पद्मवर्णा तामियो भवये श्रियं सोऽस्मिता हिरण्यप्रकारामार्द्रा ज्वलन्ती तृप्तां तर्पयन्ती पद्मे स्थिता पद्मवर्णा तामियो भवये श्रियं सोऽस्मिता हिरण्यप्रकारामार्द्रा ज्वलन्ती तृप्तां तर्पयन्ती पद्मे स्थिता पद्मवर्णा तामियो भवये श्रियं सोऽस्मिता हिरण्यप्रकारामार्द्रा ज्वलन्ती तृप्तां तर्पयन्ती पद्मे स्थिता पद्मवर्णा तामियो भवये श्रियं सोऽस्मिता हिरण्यप्रकारामार्द्रा ज्वलन्ती तृप्तां तर्पयन्ती पद्मे स्थिता पद्मवर्णा तामियो भवये श्रियं सोऽस्मिता हिरण्यप्रकारामार्द्रा ज्वलन्ती तृप्तां तर्पयन्ती पद्मे स्थिता पद्मवर्णा तामियो भवये श्रियं सोऽस्मिता हिरण्यप्रकारामार्द्रा ज्वलन्ती तृप्तां तर्पयन्ती पद्मे स्थिता पद्मवर्णा तामियो भवये श्रियं सोऽस्मिता हिरण्यप्रकारामार्द्रा ज्वलन्ती तृप्तां तर्पयन्ती पद्मे स्थिता पद्मवर्णा तामियो भवये श्रियं सोऽस्मिता हिरण्यप्रकारामार्द्रा ज्वलन्ती तृप्तां तर्पयन्ती पद्मे स्थिता पद्मवर्णा तामियो भवये श्रियं सोऽस्मिता हिरण्यप्रकारामार्द्रा ज्वलन्ती तृप्तां तर्पयन्ती पद्मे स्थिता पद्मवर्णा तामियो भवये श्रियं सोऽस्मिता हिरण्यप्रकारामार्द्रा ज्वलन्ती तृप्तां तर्पयन्ती पद्मे स्थिता पद्मवर्णा
तृप्तां तर्पयन्ति पद्मे स्थितां पद्मवर्णां तामिव भवे श्रियं तां सुस्मितां हिरण्यप्रकारामार्द्रां ज्वलन्ति तृप्तां तर्पयन्ति पद्मे स्थितां पद्मवर्णां तामिव भवे श्रियं तां सुस्मितां हिरण्यप्रकारामार्द्रां ज्वलन्ति तृप्तां तर्पयन्ति पद्मे स्थितां पद्मवर्णां तामिव भवे श्रियं तां सुस्मितां हिरण्यप्रकारामार्द्रां ज्वलन्ति तृप्तां तर्पयन्ति पद्मे स्थितां पद्मवर्णां तामिव भवे श्रियं तां सुस्मितां हिरण्यप्रकारामार्द्रां ज्वलन्ति तृप्तां तर्पयन्ति पद्मे स्थितां पद्मवर्णां तामिव भवे श्रियं तां सुस्मितां हिरण्यप्रकारामार्द्रां ज्वलन्ति तृप्तां तर्पयन्ति पद्मे स्थितां पद्मवर्णां तामिव भवे श्रियं तां सुस्मितां हिरण्यप्रकारामार्द्रां ज्वलन्ति तृप्तां तर्पयन्ति पद्मे स्थितां पद्मवर्णां तामिव भवे श्रियं तां सुस्मितां हिरण्यप्रकारामार्द्रां ज्वलन्ति तृप्तां तर्पयन्ति पद्मे स्थितां पद्मवर्णां तामिव भवे श्रियं तां सुस्मितां हिरण्यप्रकारामार्द्रां ज्वलन्ति तृप्तां तर्पयन्ति पद्मे स्थितां पद्मवर्णां तामिव भवे श्रियं तां सुस्मितां हिरण्यप्रकारामार्द्रां ज्वलन्ति तृप्तां तर्पयन्ति पद्मे